శివరామ గోవింద నారాయణ మహాదేవ శివరామ గోవింద నారాయణ మహాదేవ శివరామ గోవింద నారాయణ మహాదేవ విష్ణు నారాయణం కృష్ణం మాధవం మధుసూదనం హరిం నరహరిం రామం గోవిందం దదివామనం విష్ణు నారాయణం కృష్ణం మాధవం మధుసూదనం హరిం నరహరిం రామం గోవిందం దదివామనం విష్ణు నారాయణం కృష్ణం మాధవం మధుసూదనం హరిం నరహరిం రామం గోవిందం దదివామనం. సనాతన పద్ధతిలో ఈరోజు జన్మదినోత్సవం జరుపుకుంటున్న 50 మందికి, సనాతన పద్ధతిలో ఈరోజు వివాహ వార్షికోత్సవం జరుపుకుంటున్న 50 మందికి, పుష్యమే నక్షత్రంలో జన్మించిన 50 మందికి అనేక వేదోక్త వివాహంలో ముందర పుష్యమే నక్షత్రం, తర్వాత అంగారక గ్రహం, తర్వాత రాహుగ్రహం, తర్వాత ఆశీర్వచనం. అందరినీ కూడా గోదావరి మండలాంతర్గత తణుకు పట్టణ స్థిత సిద్ధిలక్ష్మి తణుకు పట్టణ స్థిత శ్రీ వరసిద్ధి వినాయక స్వామి సదా కాపాడాలని ఆకాంక్షిస్తూ ముందర పుష్యమే నక్షత్రం ఓం బృహస్పతి ప్రథమం జాయమాన నిశ్చయం నక్షత్రం అభిసంభూవ శ్రేష్ఠో దేవానాం మృదునాసు జిష్టో శిశోర సర్వాభయన్నోస్తు నిశ్చం పురస్తాన్ సమర్థతోన బృహస్పతిం పరిపాదవశ్చాత్ ఆదేతాగ్రేణో భయకృతాన్ స్వీర్విశ్వదయస్యామ బృహస్పతిర్వాకామేదా ప్రణోత్ససేస్యామదేశే బృహస్పతి నిశ్చాయ నైవారం వై సర్వతో వై సంబ్రహ్మవర్తస్య భవతు బ్రహ్మవర్తస్య భవతి हे देव देव मेधा सोतो देव अस्मे स्वाहा निश्चय स्वाहा ब्रह्मवर्तनाय स्थायेति अधिदेवता प्रतिदेवता देवता पुष्यमे नक्षत्राधिष्ठान देवतानुग्रह सिद्धिरस्तु ओ अंगारकग्रह ओम अग्रपौर्धादिवकल्पदे पृथिव्या अयं अपागुणे रागुं देवमदे शवनापुदे भवाक्षरालिकेशरे यच्छान सर्वदप्रधा क्षेत्रस्य विरावये भूमिये वजयामहे रावस्तं पौरैत्रासनो उदादेवुदे अधिदेवता प्रतिदेवता देवानुग्रहानुग्रहसिद्धिरस्तु राहुग्रहम् ॐ कल्याणश्चित्रावरोदेवधावत्सखा कयादिनिश्चयाविदा आयुषो विष्णुरक्रमे रसनं मादरं पुरः प्रियं सुवा नमोस्तु सर्वेभ्यो एके देवो ये अंतरिक्षे दिव्येभ्यो सर्वेभ्यो नमः अधिदेवता प्रतिदेवता देवता राहुग्रहानुग्रह सिद्धिरस्तु देवेन्द्राणि नमस्तुभ्यं देवेन्द्र प्रियभाविने विवाहं भाग्यमारोग्यं श्रियं पुत्रांश्च देहि मे नमोस्तु सर्वेभ्यो एके देवो ये अंतरिक्षे दिव्येभ्यः सर्वेभ्यो नमः ये दोरो जले दिवो ये वा सूर्यस्य रश्मिषु एतावत्सुसदकृतम्रेभ्यः सर्वेभ्यो नमः या इषवो यातधानाः ये वा वनस्पति गोरनो ये वा वटेषुषेर्देभ्यः सर्वेभ्यो नमः ज्ञानशक्तिधरस्कन्धः वल्ली कल्याण सुंदर देवसेना मनक्कांत सुब्रह्मण्य नमोस्तुते हनुमानंदना सूनो वायुपुत्रो महाबल रामेश कप्पल गणसख पिंडाक्षो विक्रम उदधिक्रमणश्चैव सीता शोक विनाशक लक्ष्मण प्राणदाता च दिग्देवस्य तत्त्वाः कादलीतानि नामानि कवीन्द्रस्य महात्मना स्वापकाले पठे नित्ययात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजीववेत् बुद्धिर्बलं विशोधयति निर्भयत्वं वाक्पटुत्वं च हनुमत्स्मरणात् गणपते अथर्वशीर्षम् ओम लं नमस्ते गणपतये तदेव प्रत्यक्षं तत्त्वमसि तदेव केवलं कर्तासि तदेव केवलं धर्तासि तदेव केवलं हर्तासि तदेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यम् अर्थं लक्ष्मी सत्यं लक्ष्मी अवत्वं माम् अवभक्तारम् अवश्रोतारम् अवधातारम् अवानुचानवशिष्यम् अवपश्चात्तादु अवपुरस्तादु अवोधरात्तादु अवदक्षिणात्तादु अवचोर्धवात्तादु अवोधरात्तादु सर्वतो मां पाहि पाहि नमन्तादु ब्रह्माण्डमयस्त्वं जन्ममयः भवानन्दमयस्त्वं
ब्रह्माख्यं ब्रह्ममयः त्वं सच्चिदानन्दद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्त्वो जायते सर्वं जगदिदं तत्त्वस्तिष्ठति सर्वं जगदिदं त्वयमेष्टति सर्वं जगदिदं त्वयि प्रज्येते त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारे स्थितो नित्यं त्वं शब्दत्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मास्तं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वमग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्तं ब्रह्मभूर्भुवस्सुवरं गणादीयं पूर्वमुच्चार्यामन्नादीयं तदनन्तरम् अनुस्वारपरतरः अर्धेन्द्रसिदं कारेण रुद्धं एतत्तव मनस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारस्यान्त्यरूपं बिन्दुरुत्तररूपं नादस्सन्धानं संहिता सन्धिः सैषा गणेशविद्या गणकऋषिः ऋजद्गायत्री छन्दः श्रीमहागणपतिर्देवता ॐ गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमं भुजधारिणं रतञ्जपरतं हस्तेन विभ्राणं मोदकध्वजं रक्तं लम्बोदरं शोकजन्मकं रक्तवाहसं रक्तगन्धानि विद्राङ्गं रक्तपुष्पे सुपूर्णं भक्तानुकण्ठिनं देवं सुरक्षाभरणस्थितम् आयुर्भोगं च विद्यादं प्रकृते पुरुषात्परम् एवं ध्यायन्ति यो नित्यं स योगी योगिनां वरः ॐ नमो व्रातपदये नमो गणपतये नमः प्रमदपदये नमस्ते सुरम्बोदराय लिङ्गाय श्रीमर्दमूर्तये नमो नमः ॐ गणानान्त्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदां शृण्वन्नोदयश्रीरसादनम् अपायो युक्तियोनसा तमहस्तावुष्यायणाय आयुषे दीर्घायुत्वाय गृह्णामि शतमानं भवति सदाय पुरुषस्येन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति यदिदेवता पुत्रदेवता सहिता विश्वमेव खड्गाधिष्ठानदेवतारूपेण अधिदेवता प्रतिदेवता सहित अङ्गारकग्रहारूपेण अधिदेवता प्रतिदेवता सहित राहुग्रहारूपेण शारदा धर्ममौलेश्वर विद्यारूपेण लक्ष्मी प्रसन्न वेङ्कटेश्वर स्वामी विद्यारूपेण वेदपुरुषानुग्रहेण रुक्मिणी सत्यभामासमेन जगद्गुरु कृष्णमूर्ति दिव्यानुग्रहेण गोदावरी मण्डलान्वित गोस्तनी समीप मनुकुपट्टन स्थित श्री मनसिद्धिविनायक स्वामी दिव्यानुग्रहेण च समस्त भक्तजनानां सकुटुम्बानां सभाभवानां सपरिवाराणां क्षेमस्थैर्यधैर्यवीर्यविलासारोग्यैश्वर्याभिवृद्धिरस्तु तदास्तु देशोऽयं निरुपद्रवोऽस्तु विश्वस्य कल्याणमस्तु सर्वे जनाः सुखिनो भवन्तु चतुस्सागरपर्यन्तं गोब्राह्मणेभ्यः शुभं भवतु सैनिकमार्गप्रवर्तकालाञ्च वीर्यवत्तरत्वसिद्धिरस्तु विष्णु नारायणं कृष्णं माधवं मधुसूदनं हरिं नरहरिं रामं गोविन्दं दधिवामनं विष्णुं नारायणं कृष्णं माधवं मधुसूदनं हरिं नरहरिं रामं गोविन्दं दधिवामनं विष्णुं नारायणं कृष्णं माधवं मधुसूदनं हरिं नरहरिं रामं गोविन्दं दधिवामनं शिवराम गोविन्द नारायण